हिमकर करनिकर मृदु मृदितलक्ष्मी सरसतर सरसिरुह सदृश दृशि देवे व्रजयुवति रतिकलह विजयि निज लीला मदमुदित वदन शशि मधुरि मणिलीये करकमल दल दलित ललित धरवंशी कलनिनद गळदमृत घन सरसि देवे सहज रस भर भरित धर हसित वीथि सतत वहद धर मणि मधुरि मणिलीये कुसुम शर शर समर कुपित मद गोपी कुच कलश घुसृण रस लस दुरसि देवे मदलुलित मृदु हसित मुषित शशि शोभा मुहुरधिक मुख कमल मधुरि मणिलीये। श्रीहरये नमः। अथ वारिणि घोरतरं फणिनं प्रतिवारयितुं कृतधीर्भगवन् द्रुतमारिथ तीरगणीपतरुं विषमारुतशोषितवर्णचयम् अधिरुह्य पदाम्बुरुहेण च तं नवपल्लवतुल्यमनोज्ञरुचा हृदवारिणि दूरतरं न्यपतः परिघूर्णितघोरतरङ्गगणे भुवनत्रयभारभृतो भवतो गुरुभारविकम्पि विजृम्भिजला परिमज्जयति स्म धनुष्शतकं तटिनी झटिति स्फुटघोषवती। अथ दिक्षु विदिक्षु परिक्षुभित भ्रमितोदरवारिणि नादभरैः उदकादुदगादुरगाधिपतिस्त्वदुपान्तमशान्तरुषान्धमनाः फणशृङ्गसहस्रविनिसृमर ज्वलदग्निकणोग्रविषाम्बुधरम् पुरतः फणिनं समलोकयथा बहुशृङ्गिणमञ्जनशैलमिव ज्वलदक्षिपरिक्षरदुग्रविशश्वसनोष्मभरः स महाभुजगः परिदश्य भवन्तमनन्तबलं समवेष्टयदस्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलिते तटगामिनि बालकधेनुगणे व्रजगेहतलेऽप्यनिमित्तशतं समुदीक्ष्य गता यमुनां पशुपाः। अखिलेषु विभो भवदीयदशामवलोक्य जिहासुषु जीवभरं फणिबन्धनमाशु विमुच्य जवादुदगम्य दहासजुषा भवता अधिरुह्य ततः फणिराजफणाननृते भवता मृदुपादरुचा कलशिञ्चितनूपुरमञ्जुमिलत् करकङ्कणसङ्कुलसङ्क्वणितम् जहृषुः पशुपास्तु तुषुर्मुनयो ववृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यति मारुतगेहपते परिपाहि समां त्वमदान्तगदात्। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। श्रीहरये नमः। रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्थितपन्नगे अमरताडितदुन्दुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमतन् पदपङ्करुहाचिरं व्यहरथा करतालमनोहरम्। त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि फणिपताववसीदति सन्नताः तदबलास्तव माधव पादयोः। अयि पुरैव चिराय परिश्रुत त्वदनुभावविलीन हृदो हिताः मुनिभिरप्यनवाप्य पथैस्तवैर्नुनुवुरीश भवन्तमयन्त्रितम्। फणिवधो जनभक्तिविलोकन प्रविकसत् करुणाकुलचेतसा फणिपतिर्भवताच्युत जीवितस्त्वयि समर्पितमूर्तिरवानमत्। रमणकं व्रज वारिधिमध्यगम् फणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समम्। फणिवधू जनदत्तमणिव्रजज्वलितहार दुकूलविभूषित तटगतैः प्रमदाश्रुविमिश्रितैः समगताः स्वजनैर्दिवसावधौ। निशि पुनस्तमसा व्रजमन्दिरम् व्रजितुमक्षम एव जनोत्करे स्वपिति तत्र भवच्चरणाश्रये दवकृशानुररुन्ध समन्ततः। प्रबुधितानथ पालय पालयेत्युदयदार्तरवान् पशुपालकान् अवितुमाशुपपाथ महानलम् किमिह चित्रमयं खलु ते मुखम्। शिखिनि वर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान्। गोपिका जीवनस्मरणं गोविन्द गोविन्द। कल्याणरूपाय कलौ जनानां कल्याणदात्रे करुणासुदाब्धे कम्पादिदिव्यायुधसत्कराय वातालयाधीश नमो नमस्ते। नारायण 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 नारायणेत्यादि जपद्भिरुच्चैः भक्तैः सदा पूर्णमहालयाय स्वतीर्थगाङ्गोपमवारिमग्न निवर्तिताशेषरुजे नमस्ते। नारायण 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 नारायण। ब्राह्मे मुहूर्ते परितः स्वभक्तैः सन्दृष्ट सर्वोत्तम विश्वरूप स्वतैल संसेवक रोगहर्त्रे वातालयाधीश नमो नमस्ते। नारायण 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 नारायण। बालान् स्वकीयान् तव सन्निधाने